मित्राणि नमो नमः। संभाषणवर्गस्य अनन्तरं प्रगतशिक्षणाय अभ्यासपुस्तकं वयं पठितुं शक्नुमः। मित्राणि वयं एतावत् पर्यन्तं भूतकालरूपाणां अभ्यासं कृतवन्तः। क्रियापदस्य स्थाने कृतवतु प्रत्ययान्तरूपाणि पठितवान् गतवान् उक्तवान् इत्यादीनि यानि सन्ति एतानि सर्वाणि कृतवतु प्रत्ययान्तरूपाणि। वयं भूतकालार्थे तेषाम् उपयोगः कथं करणीयः इति ज्ञातवन्तः। पूर्वतनपृष्ठे अन्तिमपङ्क्तौ अभवत् अभवन् इति अस्ति, तद् लकाररूपम् अस्ति। तद्विहाय अन्यानि सर्वाणि अपि क्तवतु प्रत्ययान्तरूपाणि सन्ति, तेषाम् अभ्यासं वयं कृतवन्तः। ततः अग्रे अत्र अस्ति इति क्रियापदम् अस्ति, तस्य भूतकाले रूपं भवति आसीत्। सन्ति इत्यस्य भूतकाले रूपं भवति आसन्। अस्मि इत्यस्य भूतकाले रूपं भवति आसम्। स्मः इत्यस्य भूतकाले रूपं भवति आस्म। अस्ति आसीत्, सन्ति आसन्, अस्मि आसम्, स्मः आस्म। एतेषां रूपाणाम् अभ्यासम् इदानीं कुर्मः। तदर्थम् आरम्भे एकं सम्भाषणम् अस्ति, एतद् सम्भाषणं शृणोतु। रङ्गनाथ, ह्यः भवान् कुत्र आसीत्? अहं मित्रस्य गृहे आसम्। तत्र कः विशेषः आसीत्? मित्रस्य जन्मदिनम् आसीत्। तत्र जयरामः, अनन्तः, रामकृष्णः इत्यादयः आसन् वा? आम्, सर्वे अपि आसन्। भवतः गृहतः के तत्र गतवन्तः? वयं सर्वे अपि गतवन्तः आस्म। शोभनं, सम्भाषणं वयं सर्वेपि श्रुतवन्तः। इदानीम् अभ्यासनिमित्तम् एतस्मिन् सम्भाषणे एकं द्वे त्रीणि चत्वारि पञ्च इति संख्याः यत्र सन्ति तत्र किञ्चिदिव शब्दपरिवर्तनं कृत्वा सुरेशः, गोविन्दः, मोहनः, राजीवः इति शब्दपरिवर्तनं कृत्वा पुनः सम्भाषणस्य अभ्यासः करणीयः अस्ति। तद् सम्भाषणं वयं पुनः श्रावयामः। सावधानं शृण्वन्तु। रङ्गनाथ, ह्यः भवान् कुत्र आसीत्? अहं सुरेशस्य गृहे आसम्। तत्र कः विशेषः आसीत्? सुरेशस्य जन्मदिनम् आसीत्। तत्र गोविन्दः, मोहनः, राजीवः इत्यादयः आसन् वा? आम्, सर्वे अपि आसन्। भवतः गृहतः के तत्र गतवन्तः? वयं सर्वे अपि गतवन्तः आस्म। इदानीम् एतेषां क्रियापदानां सम्यक् अभ्यासं भवन्तः कृतवन्तः सन्ति। वयम् इदानीं क्रियापदानां भूतकालरूपाणां विषये सम्यक् ज्ञानं प्राप्तवन्तः, अभ्यासमपि कृतवन्तः। इदानीं वयम् एकस्याः कथायाः साहाय्येन अन्यमपि अभ्यासं कुर्मः। प्रथमम्
एतां कथां पठतु इति पुस्तके सूचना अस्ति, किन्तु वयं कथां श्रावयामः। प्रथमं भवन्तः एतां कथां शृण्वन्तु। कश्चित् बालकः अस्ति, तस्य नाम सुधीरः। एकदा सुधीरः नगरं गच्छति, शिरस्त्राणि क्रीणाति, तेषां विक्रयणार्थं ग्रामं गच्छति। मार्गे अरण्यम् अस्ति, सुधीरः श्रान्तः भवति, सः वृक्षस्य अधः उपविशति, शिरस्त्रपेटिकां पार्श्वे स्थापयति, तत्र एव निद्रां करोति। तत्र केचन वानराः सन्ति। एकः वानरः सुधीरस्य समीपम् आगच्छति, सः पेटिकां पश्यति, उद्घाटयति, एकं शिरस्त्रं गृह्णाति, शिरसि धारयति, पुनः वृक्षस्य उपरि गच्छति, उपविशति। अन्ये अपि वानराः एतत् पश्यन्ति, ते अपि शिरस्त्रम् इच्छन्ति, अतः अधः आगच्छन्ति, शिरस्त्राणि धारयन्ति, वृक्षे उपविशन्ति। सुधीरः जागरितः भवति, पुरतः पश्यति, एकम् अपि शिरस्त्रं नास्ति। सः वानरान् पश्यति, शिरस्त्राणि तत्र सन्ति, सः दण्डं दर्शयति, वानराः वृक्षशाखाः दर्शयन्ति, सुधीरः शिलाखण्डं क्षिपति, वानराः फलानि क्षिपन्ति, सुधीरः उपायं करोति, वानराः अनुकरणशीलाः इति सः जानाति, सः स्वकीयं शिरस्त्रं भूमौ क्षिपति, सर्वे अपि वानराः शिरस्त्राणि क्षिपन्ति, सुधीरः सर्वाणि सङ्गृह्णाति, शीघ्रम् अन्यत्र गच्छति। भवन्तः सर्वे कथां श्रुतवन्तः, कथायाः अर्थमपि ज्ञातवन्तः। इदानीं कथायां स्थूलाक्षरैः दृश्यमानानि क्रियापदानि भूतकालरूपेण परिवर्तयतु इति अभ्यासः अस्ति। वयम् इदानीं परिवर्तयामः। अस्ति, आसीत्, गच्छति, गतवान्, क्रीणाति, क्रीतवान्, भवति, अभवत्, उपविशति, उपविष्टवान्, स्थापयति, स्थापितवान्, करोति, कृतवान्, सन्ति, आसन्, आगच्छति, आगतवान्, पश्यति, दृष्टवान्, उद्घाटयति, उद्घाटितवान्, गृह्णाति, गृहीतवान्, धारयति, धृतवान्, उपविशति, उपविष्टवान्, पश्यन्ति, दृष्टवन्तः, इच्छन्ति, इष्टवन्तः, आगच्छन्ति, आगतवन्तः, धारयन्ति, धृतवन्तः, उपविशन्ति, उपविष्टवन्तः, नास्ति, नासीत्, पश्यति, दृष्टवान्, सन्ति, आसन्, दर्शयति, दर्शितवान्, दर्शयन्ति, दर्शितवन्तः, क्षिपति, क्षिप्तवान्, क्षिपन्ति, क्षिप्तवन्तः, करोति,
कृतवान् जानाति ज्ञातवान् संगृह्णाति संगृहीतवान् गच्छति गतवान् वयम् इदानीं तव तु प्रत्ययान्तानां रूपाणाम् अभ्यासं सम्यक् कृतवन्तः एतावता वयं क्रियापदानां भूतकालरूपाणि कथं भवन्ति इति ज्ञातवन्तः इदानीं तेषां रूपाणाम् उपयोगं कृत्वा एतां कथां पुनः पठन्तु भवन्तः एव समीचीनम् वयम् अग्रिमम् अभ्यासं कुर्मः इदानीम् अत्र एकं कोष्टकम् अस्ति एते केचन सन्दीपः दिव्या कृष्णः इत्यादयः कस्मिन् समये कुत्र आसन् इति कोष्टके लिखितम् अस्ति एतेषां शब्दानां साहाय्येन कः कदा कुत्र आसीत् इति वक्तव्यं वयम् इदानीं वदामः सन्दीपः दशवादनं विद्यालयः सन्दीपः दशवादने विद्यालये आसीत् दिव्या एकादशवादनं क्रीडाङ्गणं दिव्या एकादशवादने क्रीडाङ्गणे आसीत् कृष्णः द्वादशवादनं गृहं कृष्णः द्वादशवादने गृहे आसीत् अहं सप्तवादनं ग्रन्थालयः अहं सप्तवादने ग्रन्थालये आसम् वयम् अष्टवादनं वित्तकोशः वयम् अष्टवादने वित्तकोशे आस्म एवं सर्वेषामपि भूतकालरूपाणाम् अभ्यासं वयं कृतवन्तः इतः परं भविष्यत्कालरूपाणाम् अभ्यासं वयं कुर्मः कानिचित् वाक्यानि सन्ति पश्यन्तु सुब्रह्मण्यः श्वः विद्यालयं न गमिष्यति सः चिकित्सालयं गमिष्यति तत्र वैद्यं द्रक्ष्यति तेन सह सम्भाषणं करिष्यति स्वस्य अनारोग्यं निवेदयिष्यति सः श्वः न क्रीडिष्यति गृहे उपविश्य पाठं पठिष्यति सुब्रह्मण्यः श्वः किं किं करिष्यति इति तत्र लिखितम् अस्ति भवान् अथवा भवती श्वः किं किं करिष्यति इति अत्र लिखतु यथा अहं श्वः मैसूरु गमिष्यामि तत्र अहं चलनचित्रं द्रक्ष्यामि बन्धुगृहं गमिष्यामि एवम् अन्यानि वाक्यानि स्वयं वक्तव्यानि वयम् एतावता ज्ञातवन्तः भविष्यत्कालरूपाणि कथं भवन्ति इति यथा गच्छति गमिष्यति पठति पठिष्यति वदति वदिष्यति हसति हसिष्यति इत्येवं रूपाणि भवन्ति किन्तु सर्वेषां धातूनां भविष्यत्कालरूपाणि समानानि न भवन्ति कुत्रचित् भिन्नप्रकारकाणि अपि भवन्ति तानि विशेषरूपाणि तानि कानि इति इदानीं वयं पठामः पिबति पास्यति पृच्छति प्रक्ष्यति ददाति दास्यति त्यजति त्यक्ष्यति जानाति ज्ञास्यति शक्नोति शक्ष्यति
शृणोति श्रोष्यति उपविशति उपवेक्ष्यति लिखति लेखिष्यति उत्तिष्ठति उत्थास्यति मिलति मेलिष्यति गृह्णाति ग्रहीष्यति। अत्र सर्वत्र रूपाणि किञ्चित् भिन्नानि जातानि सन्ति इति वयं ज्ञातवन्तः स्मः। मित्राणि, वयम् अग्रिमे पाठे पुनः मेलिष्यामः। धन्यवादाः।